ओम श्री परमात्मने नमो नमः। श्री गुरुभ्यो नमः। श्री विष्णु सहस्रनाम स्तोत्रम्। ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परश्शतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं त्वमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय मुक्त्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्माण शेषेण पावनानि च सर्वशः युधिष्ठिरश्शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरोवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्वाणवाशुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवं अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयं नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यं च यजमानस्तमेव च। अनादिनिधरं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं तवैरश्चेन्नरः सदा। परमम्यो महत्तेजः परमम्यो महत्तपः परमम्यो महद्ब्रह्म परमम्यः परायणं पवित्राणां पवित्रम्यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां योग्यः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषीणां तस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशु भवो बीजं शक्तिर्देवकीनन्दनः विसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते। विश्वं विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। पूर्वन्यासः अस्य श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता। अन्तांशु भवो भानुरिति बीजं देवकीनन्दन षष्ठेषु शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः। शङ्खभ्रमनन्दकी चक्रेति कीलकं शाङ्गधन्वा गदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं विसामासामगस्सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाले दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगः। ध्यानं क्षीरोधन्द्रप्रदेशेषु सुमणिविल्सैकदैमौक्तिकानां मालाक्लुप्तासनस्थस्फटिकमणिनिभैमौक्तिकैर्मण्डिताङ्गः शुद्धैरभ्रैर्गभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः। पुष्पादो यस्य नाभिर्व्यदुषण्डसूर्यौ च नेत्रे कर्णावाशा शिरोद्योन्मुखमपि धानो यस्य वास्ते अंथिः। अन्तस्थं यस्य विश्वं सुरनरगोभोगी गन्धर्वदैत्यैः चित्रं ब्रह्मण्यतेतिं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं
विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलानयनं योगिध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्सङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमस्तमस्तभूतानामादिभूताय भूपृते अनेकरूपरूपाय विष्णवे सर्वजिष्णवे प्रभविष्णवे शङ्खचक्रं सकीरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारभक्षस्थलशोभितस्तुभं नमामि विष्णुं शीर्षा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमं भुजश्यामं मायिदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां तैतं कृष्णमाश्रये ॐ विश्वस्मै नमः विश्वं विष्णुर्वषट्कारो भूतभव्यभवप्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वश्रीवस्थाणुभूतादिन्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मनप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरोधवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्थितिकुत्थामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्ष कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शन्म विश्वरेता प्रजाभवः आसंवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिरक्षितः विशाकपिरमेयात्मा सर्वयोगमे स्थितः वसुर्वसुनासत्यः समात्मा संविदः समः अमोघः पुण्डरीकाक्षो विश्वकर्मा वृषाकृतिः रुद्रो बहुशिरावभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मचतुर्व्यूहश्चतुर्दंश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाजिजः अनघो विनियोजेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघश्वचिरोज्जितः अतीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देश्य श्रीमानमे आत्मा महादिधृग् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः नो गोविन्दो गोविदाम्पतिः मरीचिद्रवनो हंसः सुपर्णो भजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमितुस्सर्वधृत्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षडशास्ता विशतात्मा सुरारिः गुरुर्गुरुतमो धामा सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणीद्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रभात् आवर्तनो निवृत्तात्मा संवृतः असंवत्तगो वह्निरलिनोधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभुग्विभुः तत्कर्ता सकृतः साधुर्जन्मुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टशिष्टगृच्छुचिः सिद्धार्थसिद्धसङ्कल्पः सिद्धिदसिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुःखरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिविविष्टप्रकाशनः ओजस्तेजोद्युद्धरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्तश्चन्द्रांशुभास्करद्युतिः अनुतांशुद्भवो भानुः शिशबिन्दुः सुरेश्वरः
औषधं जगदस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृत्युगावत्तो नैकमायो महाशनः अदृश्यो जगद्रूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्टशिखण्डी नहुषोऽभिषः क्रोधः क्रोधविकर्ता विश्वबाहुर्महीधरः अजितप्रथितप्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दधरो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्थारडिस्तारशूरशौर्यजनेश्वरः अनुकूलश्च तावत्तः पद्मनिभैक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृत् महद्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अरुलक्षरभूभीनः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवां समितिञ्जयः इक्षरोहितो मार्गो हेतुर्दामोदरः महीधरो महाभागो वेगवानमिताजनः उद्भवः क्षोभणो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्थिः परमस्पष्टस्पृष्टपुष्टशुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविरुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रभुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथक्षजः ऋतुस्वदर्शनः कालः परमेष्ठी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूधर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञयुज्यो महेजश्च क्रतुसत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुवृतः सुमुखः सूक्ष्मः सुघोषः सुखदस्रुत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनिस्ववशो व्यापी नैकात्मानैककर्मकृत् वत्सलो वत्सिरत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदस्यक्षरमक्षरम् अविज्ञाता सहस्रांशद्विधाता कृतलक्षणः गभस्तिनेमिस्सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः अन्तरोगोपदेर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपस्सोमः पुरुषत्तमः मनयोजयः सत्यसन्धो दाशास्तां पतिः जीवो विनेता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा मोहोदतिशयोऽन्तकः अजो महारस्वाभाव्योद्दामितः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः आर्षिः कपिलाचार्यः कृतन्यो मेदिनीपतिः त्रिपदस्कृतशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दसुषेणः कनकाङ्गदी पुष्योगभीरो गहनो गुप्तश्चक्रगदाधरः रेखास्वाङ्गोचितः कृष्णो दृढः सङ्कर्षणोचितः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमालीहलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुद्धारुणो द्रविणप्रदः दिवस्पृक्सर्वधृग्व्यासो वाचस्पतिरयो निजः दिशामासामुदस्सामा निर्वाणं भेषजम्भिषुक् सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायणं शुभाङ्गशान्तिरश्रेष्ठा कुमदः कुमलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवृत्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतांवरः श्रीवशीष श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्दोत्युद्धनेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतः चक्षुरणीशाश्वतस्थिरः पूषयो पूषणो भूतिर्विशोकशोकनाशनः अच्छिष्मानचितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरशौर्यशूरजनेश्वरः तिलोकात्मा विजितो केशवः केहिहा हनिः कामदेवः कामपालः कानीकान्तः कृतागमः अनिर्देश्यवपुर्विष्णुः वीरो नन्तो धनञ्जयः
ब्रह्मण्यो ब्रह्मगद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्म विब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेज महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुमहाहविः सद्गतिः सद्गतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यथश्रेष्ठः सन्निवासश्रियामनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुःखरोधापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः एकोनैकसवः किं यत्तत्पदमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो वृताशीलच्छलश्चलः अमानीमानदो मान्यो लोकस्वामीते लोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो विश्वोज्ज्वलः सर्वशस्त्रभुताम्बरः परग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्मुखश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविवेकपात् अमावर्तो निवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गोदरा वासो दुरारिः शुभाङ्गो लोकसारङ्गस्तुतं दुस्तं सुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्धवः सुन्दरः सुन्दो रत्ननाथस्सुलोचनः अर्को वाजस्तनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः आहृदो महागर्तो महाभूतो महानिधिः मुदः कुन्दरः कुन्दो पर्जन्यः पावनो नीलः अमृतांशो मृतवपुः सर्वण्यः सर्वतोमुखः सुलभः सुवितः निग्रोधोदुम्बरो शतश्चाणूरान्धनिषूदनः सहस्राक्षः सप्तजिह्वः सप्तैलाः सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अनुबृहत्कृशस्थूलो गुणं हिरण्यगुणो महान् अथतस्वथतस्वास्य राघवांशो वंशवर्धनः भारभृत्वद्धो योगी योगीशः सर्वकामदः आशमश्रमः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होरः प्रियकृत्यैरिवर्धनः विहाय सगतिर्ज्योतिस्सुरचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णस्तदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलो विजयः स्वस्ति स्वस्ति भुक्स्वस्ति दक्षिणः रौद्रः कुण्डलीचक्री विक्रमयोजितशासनः शब्दादिगः सप्तसः शिशिरशर्वरीकरः अक्रूरक्वेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो भीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिभूभुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पासप्रजागरः उद्भगः सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूभुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकुह्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञातभृद्यज्ञगिह्यमन्नमन्नाद एव च आत्मयोनिस्वयं जातो वैखानः सामगायनः देवकीनन्दनः षष्ठाक्षितिशः पापनाशनः शङ्खभृन्नन्दके चक्रीशान्यधन्वागदाधरः अथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नमः इति वनमाली गदीशार्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिर्चतु वनमाली गदीशार्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशार्गी शङ्खी चक्री च नन्दकी
श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं यैदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रस्तु गमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चात्रमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजां भक्तिमान्यसदोत्थाय श्रुतिगतमानसः सहस्रं वासुदेवस्य नाम्नां एतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं नाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनन्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपं गुणान्वितः रोगात्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मत्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेवभक्तानामशुभं नित्यते क्वचित् जन्म मृत्युजरा व्याधिभयं नैवोपजायते इमं स्थवं भगवतो विष्णुव्यासेन इमं स्थवमिधीयान श्रद्धा भक्तिसमन्वितः युज्येतात्मा सुखशान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौसचन्द्रार्कनक्षत्राकं भूर्मवो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः स्वशुरासुरगन्धर्वं स्वयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलं श्रुतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमनमाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरर्चितः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणो भवं योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानं एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथक् भोक्तान्यनेकशः त्रिलोकान् व्याप्ये भूतात्मा पुङ्क्ते विश्वभुगव्ययः इमं स्थवं भगवतो विष्णुव्यासेन कीर्तितम् पठेति चेत् पुरुषश्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं न ते यान्ति पराभवमां नम इति अर्जुन उवाच पद्मपत्रविशालाक्षपद्मनाभस्सुरोत्तमा भक्तानामनुरुक्तानां त्राता भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव स्योऽहमेकेन श्लोकेन स्तुत एव न संशयः ॐ नमः इति व्यास उवाच वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नमः इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पंडितैः नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वरोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीरामनामवरानन ॐ नमः इति ब्रह्म उवाच नमोऽस्तुरन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिगधारिणे नमः सहस्र
सहस्रकोटियुगधारिणे नमो नमः इति। संजय उवाच यत्र योगेश्वरः कृष्णो तत्र पार्थोऽथंसरा तत्र श्रीविजयो भूतिर्ध्रुवानीतिर्मतिर्मम। श्रीभगवानुवाच अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमम् अहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आत्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना भात् प्रकृते स्वभावात् करोमि यद्यत् सकलं तस्मै नारायणायेति समर्पयामि। यदक्षरः परभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते। सर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। सर्वं श्रीकृष्णार्पणमस्तु। नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते। नमस्ते गरुडारूढे गोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते। सर्पण्ये सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते। सिद्धिबुद्धिप्रदे देवी भक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते। आद्यन्तरहिते देवी आदिशक्तिमहेश्वरी योगन्ये योगसम्भूते महालक्ष्मी नमोऽस्तुते। स्थूलसूक्ष्महारौद्रे महालक्ष्मी महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातः महालक्ष्मी नमोऽस्तुते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातः महालक्ष्मी नमोऽस्तुते। महालक्ष्मीष्टोत्तरस्तोत्रं यः पठेत् भक्तिमान्यः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठे नित्यं महापापविनाशनं द्विकाले यः पठेत् नित्यं धनधान्यं समन्वितः त्रिकाले यः पठेत् नित्यं महाशक्तिविनाशनं महालक्ष्मी भवेत् नित्यं प्रसन्ना वरदा शुभा। इति श्रीमहालक्ष्मीष्टोत्तरस्तोत्रं सम्पूर्णम्। हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत्। श्रीकृष्णार्पणमस्तु। Thank you. Thank you so much, Arjun. That was wonderful chanting. Thank you so much for chanting for us. Thank you.